अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। जम्मू-कश्मीरे विधानसभा निर्वाचनस्य प्रथमचरणाय प्रातः 7:00 मतदानं प्रारब्धं स्यात्। प्रदेशस्य 24 विधानसभासनेषु 19,200 प्रत्याशिनां राजनीतिकभाग्यनिर्णयः भविष्यति। हरियाणा विधानसभा निर्वाचनम् उद्दिश्य भाजपेति दलं समेत्य सकलानि अपि राजनीतिकदलानि सर्वसम्भवं समाचरन्ति प्रचारम्। तावत् कांग्रेस दलस्य अध्यक्षः खड्गे इत्येषः अद्य नवदिल्ल्यां समाचरेत् वार्ताहर सम्मेलनम्। प्रधानमन्त्री नरेन्द्र मोदी सेप्टेम्बर मासस्य 21तः 23 दिनाङ्कं यावत् संयुक्तराज्य अमेरिका देशस्य यात्रां समाचरिष्यति। क्वाड नेतॄणां शिखर सम्मेलने सहभागितां समाचरिष्यति। तत्र हि संयुक्तराष्ट्र महासभायां समिट ऑफ द फ्यूचर इत्येतत् सम्मेलनमपि सम्बोधयिष्यति प्रधानमन्त्री मोदी। राष्ट्रिय जनतान्त्रिक संयुतेः तृतीय कार्यकालस्य 100 दिनानि पूर्णताङ्गतानि। अनेके केन्द्रीय मन्त्रिणः निज निज मन्त्रालयानां प्रस्तुतवन्तः कार्यविवरणपत्राणि उपलब्धीः च वर्णितवन्तः। वित्तमन्त्रिपदासीना निर्मला सीतारमणः अद्य एनपीएस इति वात्सल्ययोजनायाः कुर्यात् शुभारम्भम्। पितरः पेन्शन इति अधिलेखामाध्यमेन बालानां भविष्यार्थं कर्तुं प्रभविष्यन्ति धनसंरक्षणम्। ज्ञानवापी प्रकरणे वाराणसी स्थिते जनपदस्थे न्यायालये अद्य भवेत् वादश्रवणम्। हिन्दूपक्षस्य वैज्ञानिकविधिना सर्वेक्षणस्य अभियाचना। तावत् हिन्दूपक्षेण कथितं विना खननं नैव पूर्णं भविष्यति सर्वेक्षणम्। क्रीडावार्तायां चेस ओलिम्पियाड इति प्रतियोगितायाः 7मे चरणे अद्य भारतीय पुरुषदलस्य साम्मुख्यं चीनदलेन समम्। तावत् महिलादलं जॉर्जियादलेन समं स्पर्धिष्यते। अनुक्रमं 6ठवारं जयस्य अनन्तरं स्वर्णपदकार्जयार्थं भविष्यति भारतीयदलस्य दृष्टिः। एताः आसन् प्रवाहि वार्ताः। साम्प्रतं वार्ताः विस्तरेण। हरियाणा विधानसभा निर्वाचनं निज निज पक्षे कर्तुं सकलानि अपि राजनीतिकदलानि तत्र सर्वसम्भवं प्रयासं समाचरन्ति। प्रदेशे प्रचारस्य जनसभानां च क्रमः सजवं समाचर्यमाणः अस्ति। अत्र क्रमे भाजपेति दलं समेत्य कांग्रेस दलस्य अध्यक्षः मल्लिकार्जुन खड्गे इत्येषः अद्य नवदिल्ल्यां वार्ताहर सम्मेलनं समाचरेत्। अद्य जम्मू-कश्मीर विधानसभा निर्वाचनस्य प्रथमचरणाय प्रातः 7:00 मतदानं प्रारब्धं स्यात्, यद्धि सायं 6:00 यावत् प्रचलेत्। निर्वाचनस्य प्रथमे चरणे एतस्मिन् प्रदेशस्य 24 विधानसभासनेषु मतदानानि भवन्ति। ध्येयं यत् राज्ये एकदशकानन्तरम् आयोज्यमानाय विधानसभा निर्वाचनाय प्रशासनं सजवं सन्नद्धम् अस्ति। प्रदेशे शान्तिपूर्णं मतदानं भवेत्। एतदर्थं प्रदेशे सुरक्षायाः व्यापकाः प्रबन्धाः प्रकल्पिताः सन्ति। तावत् जम्मूक्षेत्रस्य 3 जनपदेषु अथ कश्मीरोपत्यकायाः 4 अपि जनपदेषु व्यापृतेषु 24 आसनेषु 90 निर्दलीयप्रत्याशिनः समेत्य 19,200 प्रत्याशिनः निर्वाचनं स्पर्धन्ते। प्रथमे चरणे एतस्मिन् येषु आसनेषु निर्वाचनम् आयोज्यमानम् अस्ति तेषु पंपोर, त्राल, पुलवामा, कुलगाम, देवसर, कोकेरनाग, अनंतनाग, पहलगाम, किश्तवाड़, डोडा, रामबन, बेनिहाल इत्यादीनि आसनानि सन्ति। प्रधानमन्त्री नरेन्द्र मोदी प्रवर्तमान मासस्य अर्थात् सेप्टेम्बर मासस्य 21 दिनाङ्कतः 23 दिनाङ्कं यावत् संयुक्तराज्य अमेरिका देशस्य आधिकारिकीं यात्रां समाचरिष्यति। यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी प्रथमं तावत् 21 दिनाङ्के विल्मिङ्ग्टन्, डेलावेयर इत्यत्र 4थे क्वाड नेतॄणां शिखरसम्मेलने सहभागितां समाचरेत्, यस्य आतिथ्यं संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः समाचरेत्। तत्रैव प्रधानमन्त्री मोदी सेप्टेम्बर मासस्य 22 दिनाङ्के न्यूयॉर्क नगरे भारतीयं समुदायं सम्बोधयिष्यति। ततः अनन्तरं च सः संयुक्तराज्य अमेरिकायाः वाणिज्यप्रमुखैः समं मेलनं करिष्यति।
एतदनन्तरं प्रधानमन्त्री मोदी वैश्विकनेतृभिः सह द्विपक्षीयां मन्त्रणामपि करिष्यति। ततः अनन्तरं सेप्टेम्बर् मासस्य 23 दिनाङ्के प्रधानमन्त्री मोदी न्यूयॉर्क नगरे आयोजयिष्यमाणायां संयुक्तराष्ट्रमहासभायां समिट ऑफ द फ्यूचर इत्येतत् सम्मेलनमपि सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी भुवनेश्वर नगरे ओडिशा प्रशासनस्य सुभद्रा योजनां समुद्घाटितवान्। महिला केन्द्रिता इयं योजना राज्यस्य 1 कोट्यधिक महिलाभ्यः लाभकरी भवेत्। योजनायाः अन्तर्गतं वयसः 21 वर्षतः 60 वर्षपर्यन्तं सर्वाः लाभार्थिन्यः अर्हाः भवेयुः। लाभार्थी महिलाभ्यः तावत् 5 वर्षावधिं यावत् 50,000 रूप्यकाणि प्रदास्यन्ते। प्रतिवर्षं चरणद्वये 10,000 रूप्यकाणि लाभार्थी महिलानां लेखासु प्रेषयिष्यन्ते। सुभद्रा योजनया लाभान्वित महिलाभ्यः सहायता राशिपत्रं प्रधानमन्त्री वितीर्णवान्। अथ 10 लक्षाधिकानां लाभार्थी महिलानां लेखासु धन हस्तान्तरण प्रक्रियां प्रथमतया असौ समारभेत। सुभद्रा योजना की सौगात हमारी माताओं बहनों को दी है। इसका लाभ उड़ीसा की 1 करोड़ से ज्यादा महिलाओं को मिलेगा। इस योजना के तहत महिलाओं को कुल 50,000 रुपये की राशि दी जाएगी। ये पैसा समय समय पर आपको मिलता रहेगा। ये राशि सीधे माताओं बहनों के बैंक खाते में भेजी जाएगी। बीच में कोई बिचौलिया नहीं, सीधा आपके पास। तत्रैव ग्रामक्षेत्रीयां प्रधानमन्त्री आवास योजनां PM अर्बन 2.0 इत्येतां च समेत्य विभिन्न योजनानां शिलान्यासं लोकार्पणं च प्रधानमन्त्री अकरोत्। यत्र रेलविकासपराः 28 कोटि रूप्यकात्मिक्यः अथ राष्ट्रिय राजमार्ग सम्बद्धाः 1,000 कोटि रूप्यकात्मिक्यः परियोजनाः सम्मिलिताः सन्ति। प्रधानमन्त्री तत्र आवास योजनायाः 26 लक्ष लाभार्थिभ्यः तेषां गृहकुञ्चिकाः समर्पितवान्। अथ 13 लक्ष लाभार्थिभ्यः प्रथमदेयराशेः हस्तान्तरणं कृतवान्। प्रधानमन्त्री तत्र उक्तवान् यत् केन्द्रप्रशासनेन स्वीय कार्यकालस्य आरम्भिकेषु 100 दिवसेषु एव युव निर्धन कृषक महिला वञ्चितानां हितकराः निर्णयाः तीव्रतया स्वीकृताः सन्ति। वित्तमन्त्रिपदासीना निर्मला सीतारमणः अद्य NPS इति वात्सल्ययोजनायाः कुर्यात् शुभारम्भम्। तत्र नवदिल्ल्याम् आयोज्यमाने मुख्यसमारोहे प्रायः 75 स्थानानि दृश्यश्रव्यतन्त्रमाध्यमेन संयुक्तानि भवेयुः। एषः पदक्रमः भारतस्य यूनः वित्तीयरूपेण इतोपि अधिकं सुरक्षितं स्वतन्त्रं च निर्मातुं महत्त्वपूर्णः अस्ति। एतेन योजना माध्यमेन पितरः पेन्शन् इति अधिलेखा माध्यमेन बालानां भविष्यार्थं धनसंरक्षणं कर्तुं प्रभविष्यन्ति इति अवधेयम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य राजस्थान मध्यप्रदेशयोः यात्रायां भवेत्। अत्र क्रमे राष्ट्रपतिः जयपुरे स्थितस्य मालवीय राष्ट्रिय प्रौद्योगिकी संस्थानस्य MNIT इत्येतस्य 18 दीक्षान्त समारोहे मुख्यातिथित्वेन उपस्थिता स्यात्। सममेव राष्ट्रपतिः संस्थान परिसरे नवनिर्मितस्य अरावलीति बालक छात्रावासस्य उद्घाटनमपि कुर्यात्। तावत् यात्रायाः द्वितीये चरणे राष्ट्रपतिवर्या मध्यप्रदेशस्य इन्दौर नगरे मृगनयनीति मध्यप्रदेश एम्पोरियम इत्यत्र स्थानीय हस्तवेमादिकर्मिभिः समं संवादं साधयिष्यति। तत्रैव राष्ट्रपतिः तत्र हस्तवेमादीनाम् उत्पादानां विक्रयणं संवर्धयितुम् उत्पादानानां क्रयणमपि करिष्यति। मणिपुर प्रकरणम् आलक्ष्य केन्द्रीय गृहमन्त्री उक्तवान् यत् स्थायि शान्तेः निमित्तं कार्यनिर्देशिका सिद्धा अस्ति। असौ उक्तवान् यत् भारतेन म्यांमार सीमायां फेन्सिंग इति कार्यम् आरब्धमस्ति। मणिपुरे अपि अपेक्षितस्थानेषु CRPF इत्यस्य भटाः नियुक्ताः सन्ति। एतेन सहैव केन्द्रीयमन्त्री उक्तवान् यत् विगतेषु 3 मासेषु
कापि महती दुर्घटना न सञ्जाता अथ द्वाभ्यां जातिसमूहाभ्यां सह वार्तालापः प्रवर्तमानः अस्ति। एकं राष्ट्रम् एकं निर्वाचनम् इत्येतद् आलक्ष्य देशे राजनीतिः प्रवर्तमाना अस्ति। एतन्मध्ये केन्द्रीय गृहमन्त्री अमितशाहः वन नेशन वन इलेक्शन अर्थात् एकं राष्ट्रम् एकं निर्वाचनम् इत्येतदालक्ष्य उक्तवान् यत् एतस्मिन् मोदी प्रशासनस्य कार्यकाले देशे युगपत् निर्वाचनप्रक्रियाम् आनयामः इति। ज्ञानवापी प्रकरणे वाराणसी स्थिते जनपदस्थे न्यायालये अद्य वादश्रवणं भवेत्। हिन्दूपक्षस्य वैज्ञानिकविधिना सर्वेक्षणस्य अभियाचना अस्ति। तावत् हिन्दूपक्षेण कथितमस्ति यत् विना खननं सर्वेक्षणं नैव पूर्णं भविष्यति इति। दिल्ल्याः नूतनमुख्यमन्त्रित्वेन चिता आतिशी इत्येषा अरविन्द केजरीवालं प्रति धन्यवादं प्रकटितवती। सा केजरीवालस्य निर्णये प्रसन्नतां प्रकटितवती अथ उक्तवती यत् दलस्य विधायकेभ्यः अथ दिल्लीवासिभ्यः अरविन्द केजरीवालः एव मुख्यमन्त्री अस्ति। लेबनान देशस्य राजधान्यां बेरूत इत्यत्र हिजबुल्ला संघटनस्य सदस्यानां सहस्राधिकेषु पेजर इति यन्त्रेषु विस्फोटः अभवत्। एतस्मिन् विस्फोटे एतावता 9 जनानां मृत्युः अभवत् अथ प्रायः 300 संख्याकाः हिजबुल्ला सदस्याः व्रणिताः। तत्रैव हिजबुल्ला संघटनेन पेजर यन्त्रेषु विस्फोटाय इस्राएल देशः दोषित्वेन ख्यापितः अस्ति। हंगरी देशस्य राजधान्यां बुडापेस्ट इत्यस्य प्रवर्तमानायाः 45तम्याः चेस ओलम्पियाड इति प्रतियोगितायाः 7मे चरणे अद्य भारतीयपुरुषदलस्य सामुख्यं चीन दलेन समं भवेत्। तावत् महिलादलं जॉर्जिया दलेन समं स्पर्धिष्यते। अनुक्रमं 6ठवारं जयस्य अनन्तरं भारतीयदलस्य दृष्टिः स्वर्णपदकार्जयार्थं भवेत्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।